ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान् शृण्वन् कोटिभिस्सीदसादनम्। ॐ हिरण्यवर्ण चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो तामाह जातवेदो लक्ष्मीमलपगामिनीं यस्यां हिरण्यं ब्रह्मणो पूर्णं दधाति मधव्यो शालेति एकधा ब्रह्मणुपहरति एकदैव यजमानायुस्तेजो दधाति। सम्राजं च विराजं च राजाधिराजाय पुरुषाय साहिने नमो वयं वै श्रवणाय कुर्महे। अहर्निशं मया दासोऽयं इति मां मत्वा विघ्नेश्वर सर्व अपराधान् क्षम्यतां मम सहकुटुम्बस्य क्षेम स्थिता विघ्नेश्वर देवता अनुग्रह प्रसाद सिद्धिरस्तु। नमो वयं वै श्रवणाय कुर्महे। समेकाभाङ्कालकामाय वक्यं परमेश्वरो वै ಶ್ರವಣೋ ದಧಾರಂತರ ಉನ್ನತ ಪದವಿ ಯೋಗ್ಯತಾ ಫಲಸಿದ್ಧರ ರಾಷ್ಟ್ರ ದೇಶೀಯ ಉನ್ನತ ಪದವಿ ಯೋಗ್ಯತಾ ಫಲಸಿದ್ಧಿರಸ್ತು। ಸಕಲ ಮನೋಭೀಷ್ಟ ಫಲಸಿದ್ಧಿರಸ್ತು। ಓಂ ಸಹನಾ ಭವತು ಸಹ ವೀರ್ಯಂ ಕರವಾವಹೈ ತಸ್ಮಿನಾವಧೀತಮಸ್ತು ಮಾ ವಿದ್ವಿಷಾವಹೈ। ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿ। ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान् शृण्वन् कोटिभिस्सीदसादनम्। ॐ हिरण्यवर्ण चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो तामाह जातवेदो लक्ष्मीमलपगामिनीं यस्यां हिरण्यं ब्रह्मणो पूर्णं दधाति मधव्यो शालेति एकधा ब्रह्मणुपहरति एकदैव यजमानायुस्तेजो दधाति। सम्राजं च विराजं च राजाधिराजाय पुरुषाय साहिने नमो वयं वै श्रवणाय कुर्महे। अहर्निशं मया दासोऽयं इति मां मत्वा विघ्नेश्वर सर्व अपराधान् क्षम्यतां मम सहकुटुम्बस्य क्षेम स्थिता विघ्नेश्वर देवता अनुग्रह प्रसाद सिद्धिरस्तु। नमो वयं वै श्रवणाय कुर्महे। समेकाभाङ्कालकामाय वक्यं परमेश्वरो वै ಶ್ರವಣೋ ದಧಾರಂತರ ಉನ್ನತ ಪದವಿ ಯೋಗ್ಯತಾ ಫಲಸಿದ್ಧರ ರಾಷ್ಟ್ರ ದೇಶೀಯ ಉನ್ನತ ಪದವಿ ಯೋಗ್ಯತಾ ಫಲಸಿದ್ಧಿರಸ್ತು। ಸಕಲ ಮನೋಭೀಷ್ಟ ಫಲಸಿದ್ಧಿರಸ್ತು। ಓಂ ಸಹನಾ ಭವತು ಸಹ ವೀರ್ಯಂ ಕರವಾವಹೈ ತಸ್ಮಿನಾವಧೀತಮಸ್ತು ಮಾ ವಿದ್ವಿಷಾವಹೈ। ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿ। Okay.